स्त्रीमहालक्ष्मी अष्टक नमस्ते स्तु महामाय स्त्रीपीठे सुरपूजिते शङ्खचक्रगदाहस्ते महालक्ष्मी नमस्तुते नमस्ते गरुडारुढे कोलासुरभयङ्करे सर्वपापहरे देवि महालक्ष्मी नमस्तुते ते सर्वज्ञे सर्ववरदे सर्वदुःखभयङ्करी भयङ्करि सर्वदुःख हरे महालक्ष्मी नमस्तु ते सिद्धिबुद्धिप्रदे देवि भक्तिमुक्तिप्रदायिनी मन्त्रमूर्ते सदा देवि महालक्ष्मी नमस्तु ते अजन्तरहिते देवी योगजे योगशम्भूते महालक्ष्मी नमस्तु ते स्थूलसूक्ष्ममहारौद्रे महाशक्ति महोदरे महापापहरे देवि महालक्ष्मी नमस्तु ते देवी, देवि परब्रह्मस्वरूपिणि परमेष्मे जगन्माता महालक्ष्मी नमस्तु ते श्वेताम्बरे धरे देवि नानालङ्कारभूषिते दे। जगस्थिते जगन्माता महालक्ष्मी नमस्तु ते महालक्ष्माष्टस्तोत्रयः पठे द्वीयमान्नरः सर्वसिद्धि राज्यप्रम राज्यप्रावनपति सर्वदा एककाले पठन् नित्यं महापापविनाशनं यः पठे नित्यं धनधान्यसमन्वितः त्रिकालयं पठन्नित्य महाशत्रुविनाशनं महा नित्यं प्रसन्नता वरदाशुभीलक्ष्मीदेवेभ्यो नमः सर्वमङ्गलमङ्गल्ये शिवे सर्वार्थसाधिके त्र्यम्बके गौरि नारायणे नमोऽस्तु ते